श्रीकृष्णस्तवराजः कृष्णदासविरचितः अनन्तकन्दर्पकलाविलासं किशोरचन्द्रं रसिकेन्द्रशेखरं श्यामं महासुन्दरतानिदानं श्रीकृष्णचन्द्रं शरणं गतोऽस्मि। अनन्तविद्युद्युतिचारुपीतं कौशेयसंवीतनितम्बबिम्बम् अनन्तमेघच्छवि दिव्यमूर्तिं श्रीकृष्णचन्द्रं शरणं गतोऽस्मि। महेन्द्रचापच्च विपिच्छचूडं कस्तूरिकाचित्रकशोभिमालं मन्दादरोद्वर्ण विशालनेत्रं श्रीकृष्णचन्द्रं शरणं गतोऽस्मि। प्राजिष्णुगल्लं मकराङ्कितेन विचित्ररत्नोज्ज्वलकुण्डलेन कोटिन्दुलावण्यमुखारविन्दं श्रीकृष्णचन्द्रं शरणं गतोऽस्मि। वृन्दाटवीमज्जुलकुञ्जवाद्यं श्रीराधया सार्धमुदारकेलिम् आनन्दपुञ्जं ललितादिदृश्यं श्रीकृष्णचन्द्रं शरणं गतोऽस्मि। केयूरकङ्कणश्रीग्रैरवेयहारावलि मुद्रिकाभिः विभूषितं किङ्किणी नूपुराभ्यां श्रीकृष्णचन्द्रं शरणं गतोऽस्मि। विचित्ररत्नोज्ज्वल दिव्यवासा प्रगीत रामागुणरूपलीलं मुहुर्मुहुः प्रोदितरोमहर्षं श्रीकृष्णचन्द्रं शरणं गतोऽस्मि। श्रीराधिकेयादरसेवनेन माद्यान्तमुच्चैरतिकेलिलोलं स्मरोन्मदान्धं रसिकेन्द्रमौलिं श्रीकृष्णचन्द्रं शरणं गतोऽस्मि। अङ्के निधाय प्रणयेन राधां मुहुर्मुहुर्चुम्बित तन्मुखेन्दुं विचित्रवेषैः कृततद्विभूषणं श्रीकृष्णचन्द्रं शरणं गतोऽस्मि। इति श्रीकृष्णदासविरचितः श्रीकृष्णस्तवराजः सम्पूर्णः।